द्रुपदो द्रौपदेयाश्च सर्वशः पृथिवीपते सौभद्रश्च महाबाहुः शङ्कान् दद्मुः पृथक् पृथक् द्रुपदो द्रौपदेयाश्च सर्वशः पृथिवीपते सौभद्रश्च महाबाहुः शङ्कान् दद्मुः पृथक् पृथक् द्रुपदो द्रौपदेयाश्च द्रुपदो द्रौपदेयाश्च द्रुपदो द्रौपदेयाश्च द्रुपदो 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 द्रौपदेयाश्च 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 द्रुपदो द्रौपदेयाश्च द्रुपदो द्रौपदेयाश्च द्रुपदो द्रौपदेयाश्च सर्वशः पृथिवीपते सर्वशः पृथिवीपते सर्वशः पृथिवीपते सर्वशः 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 पृथिवीपते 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 सर्वशः पृथिवीपते सर्वशः पृथिवीपते सर्वशः पृथिवीपते सर्वशः पृथिवीपते द्रुपदो द्रौपदेयाश्च सर्वशः पृथिवीपते द्रुपदो द्रौपदेयाश्च सर्वशः पृथिवीपते द्रुपदो द्रौपदेयाश्च सर्वशः पृथिवीपते सौभद्रश्च महाबाहुः सौभद्रश्च महाबाहुः सौभद्रश्च महाबाहुः सौभद्रश्च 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 महाबाहुः महाबाहुः सौभद्रश्च महाबाहुः सौभद्रश्च महाबाहुः सौभद्रश्च महाबाहुः शङ्कान् दद्मुः पृथक् पृथक् शङ्कान् दद्मुः पृथक् पृथक् शङ्कान् दद्मुः पृथक् पृथक् शङ्कान् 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 दद्मुः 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 पृथक् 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 शङ्कान् दद्मुः पृथक् पृथक् शङ्कान् दद्मुः पृथक् पृथक् शङ्कान् दद्मुः पृथक् पृथक् सौभद्रश्च महाबाहुः शङ्कान् दद्मुः पृथक् पृथक् सौभद्रश्च महाबाहुः शङ्कान् दद्मुः पृथक् पृथक् सौभद्रश्च महाबाहुः शङ्कान् दद्मुः पृथक् पृथक् द्रुपदो द्रौपदेयाश्च सर्वशः पृथिवीपते सौभद्रश्च महाबाहुः शङ्कान् दद्मुः पृथक् पृथक् द्रुपदो द्रौपदेयाश्च सर्वशः पृथिवीपते सौभद्रश्च महाबाहुः शङ्कान् दद्मुः पृथक् पृथक्